एकोनविंशः सर्गः। तारागमनं। स वानरमहाराजः शयानः शरविक्षतः प्रयुक्तो हेतुमद्वाक्यैर्नोत्तरं प्रतपद्यत अश्मभिः परिभिन्नाङ्गः पादपैराहतो भृशं रामबाणेन जक्लान्तो जीवितान्ते मुमोहसः तं भार्याबाणमोक्षेण रामदत्तेन संयुगे हतं प्लवकशार्दूलं ताराशुश्राववालिनं सा पुत्रा प्रियं श्रुत्वा वधं भर्तुः सुदारुणं निष्पपात भषन्त्रस्ता मृगीव गिरिगह्वरात् ये त्वदङ्गपरिवारा वानरा भीमविक्रमाः ते सुकर्ममवलोक्य रामं तस्तापदुद्रवोः सा ददर्श ततस्तस्तान् हरीनापततोद्धृतं यूथादिव परिभ्रष्टान् मृगान् निहतयूथपान् तानुवाच समासाद्य दुःखितान् दुःखिता सती रामवित्रासितान् सर्वान् अनुबद्धानि वेषुभिः वानरा राजसिंहस्य यस्य यूयं पुरःसराः तं विहाय सुसन्त्रस्ताः कस्माद्रवथ दुर्गताः राजहेतोः स चेद्भ्राता भ्रात्रा रौद्रेण पातितः रामेण प्रहितैरौद्रैर्मार्गणैर्दूरपातिभिः कपिपन्त्या वच श्रुत्वा कपयः कामरूपिणः प्राप्तकालमवक्लिष्टमोचुर्वचनमङ्गनां जीवपुत्रे निवर्तस्व पुत्रं रक्षस्व चाङ्गदम् अन्तको रामरूपेण हत्वा नेतिवालिनं क्षिप्तान् वृक्षान् समाविध्य विपुलाश्च शिलास्तथा वाली वज्रसमैर्बाणैर्रामेण विनिपातितः अभिद्रुतमिदं सर्वं विद्रुतं प्रसृतं बलं तस्मिन् प्लवकशार्दूले हते शक्रसमप्रभे रक्षितां नगरद्वारमङ्गतश्चाभिषिच्यतां पदस्थं मालिनः पुत्रं भजिष्यन्ति प्लवङ्गमाः अथवा रुचितं स्थानमिहते रुचिरानने आविशन्ति हि दुर्गाणि क्षिप्रमन्यानि वानराः अभार्याश्च सभार्याश्च सन्त्यत्र वनचारिणः लुब्धेभ्यो विप्रयुक्तेभ्यः स्वेभ्यो नस्तुमुलं भयम् अल्पान्तरगतानां तु श्रुत्वा वचनमङ्गना आत्मनः प्रीतिरूपं सा बभाषे चारुहासिनी पुत्रेण मम किं कार्यं किं राज्येन किमात्मना कपिसिंहे महाभागे तस्मिन् भर्तरि नाश्यति पादमूलं गमिष्यामि तस्यैवाहं महात्मनः योऽसौ रामप्रयुक्तेन शरेण विनिपातितः एवमुक्त्वा पदुद्राव रुदन्ती शोककर्षिता शिरश्चोरश्च बाहुभ्यां दुःखेन समभिघ्नति आवज्रन्ति ददर्शाथ पतिं निपतितं भुवि हन्तारं दानवेन्द्राणां समरेष्वनिवर्तिनां श्वेप्तारं पर्वतेन्द्राणामुज्राणामिव वासवं महावातसमाविष्टं महामेघौ घनिस्वनं शक्रतुल्यपराक्रान्तं मृष्टवेवोपरतं नर्दन्तं नर्दतां भीमं शूरं शूरेण पातितं शार्दूलेनामिषस्यार्थे मृगराजं यथा हतम् अर्चितं सर्वलोकस्य सपताकं सवेदिकं नागहेतोः सुपर्णेन चैत्यमुन्मथितं यथा अवष्टभ्य च तिष्ठन्तं ददर्श धनुरुत्तमं रामं रामानुजं चैव भर्तुश्चैवानुजं शुभं ताननीत्य समासाद्य भर्तारं निहतं रणे समीक्ष्य व्यथिता भूमौ सम्भ्रान्ता निपपातः सुप्त्वेव पुनरुत्थाय आर्यपुत्रेति शोचति रुरोदसा पतिं दृष्ट्वा सन्दितं मृत्युदामभिः तामवेक्ष्य सुग्रीवः क्रोशन्तीं कुररीमिव विषादमगमत्कष्टं दृष्ट्वा चाङ्गतमागतम् इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां किष्किन्धाकाण्डे तारागमनं नाम एकोनविंशः सर्गः। जानकीकान्तस्मरणं जय जय राम राम।